जय श्रीमन्नारायण अंडी थर्ड डे। अस्य श्री विष्णोर्दिव्य सहस्रनाम स्तोत्र महामंत्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्ठुप् छन्दः श्री महाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां सुद्भवो भानुरिति बीजं देवकी नन्दनश्रेष्ठेति शक्तिः उद्भवः क्षोभनो देव इति परमो मन्त्रः शङ्खभृङ्नन्दकी चक्रीति कीलकं शाङ्गधन्वा गदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिशामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः। जय श्रीमन्नारायण।